ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ಮಂತ್ರಾಲಯ ಶ್ರೀ ರಾಘವೇಂದ್ರ ಸ್ವಾಮಿಗಳ ಈ ಮಂತ್ರವನ್ನು ಶ್ರೀ ರಾಘವೇಂದ್ರ ಅಷ್ಟಕ ಸ್ತೋತ್ರದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವುದು ಈ ಮಂತ್ರ ಅತ್ಯಂತ ವಿಶೇಷ ಮತ್ತು ಶಕ್ತಿಶಾಲಿಯಾಗಿದೆ ಈ ಮಂತ್ರವನ್ನು ಅತ್ಯಂತ ಭಕ್ತಿ ಪ್ರೀತಿ ಮತ್ತು ಶ್ರದ್ಧೆಯಿಂದ ಪ್ರತಿದಿನ ಬೆಳಿಗ್ಗೆ ಕೇಳಿದ್ರೆ ಮಂತ್ರಾಲಯ ಶ್ರೀ ಗುರು ರಾಘವೇಂದ್ರರ ಆಶೀರ್ವಾದದಿಂದ ಮನಸ್ಸಿನ ಎಲ್ಲಾ ಆಸೆಗಳು ತುಂಬಾ ಕಮ್ಮಿ ಸಮಯದಲ್ಲಿ ಈಡೇರ್ತವೆ ಎಲ್ಲಾ ರೀತಿಯ ಸಮಸ್ಯೆಯಿಂದ ಮುಕ್ತಿ ಸಿಗ್ತದೆ ಮನಸ್ಸಿಗೆ ಸ್ಥಿರತೆ ಮತ್ತು ಧೈರ್ಯ ಬರ್ತದೆ ಹಾಗೂ ಮನಸ್ಸು ಶಾಂತವಾಗಿರ್ತದೆ ಇಷ್ಟೇ ಅಲ್ಲದೆ ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿದಿನ ಕೇಳಿದ್ರೆ ಜನ್ಮ ಜನ್ಮಾಂತರಗಳ ಪಾಪವೂ ಕೂಡ ನಾಶವಾಗ್ತದೆ ಶ್ರೀ ಗುರು ರಾಘವೇಂದ್ರ ಸ್ವಾಮಿಗಳ ಮಂತ್ರಾಲಯದಲ್ಲಿರುವ ದೇವಾಲಯ ಪ್ರಸಿದ್ಧವಾಗಿದೆ ಆದರೆ ಮಂತ್ರಾಲಯದ ಬಗ್ಗೆ ತುಂಬಾ ಜನರಿಗೆ ಗೊತ್ತಿಲ್ಲ ಮುನ್ನೂರ ಅರವತ್ತು ವರ್ಷಗಳ ಹಿಂದೆ ಮಂತ್ರಾಲಯ ಅನ್ನುವ ಊರೇ ಇರಲಿಲ್ಲ ಈಗ ಮಂತ್ರಾಲಯ ಎಲ್ಲಿ ಇದೆಯೋ ಮುಂಚೆ ಆ ಜಾಗ ಅದೋನಿ ನವಾಬರ ವಶದಲ್ಲಿತ್ತು ಅವರು ಆ ಜಾಗವನ್ನು ಮಾಧವ ಮಠಕ್ಕೆ ದಾನ ಮಾಡಿದ್ರು ಆ ಜಾಗದ ಹೆಸರು ಮಂಚಾಲ ಆಗಿತ್ತು ಮಂಚಾಲ ಅನ್ನುವುದು ತೆಲುಗು ಭಾಷೆಯ ಹೆಸರು ಈ ಮಂಚಾಲದಿಂದಲೇ ಮಂತ್ರಾಲಯ ಅನ್ನುವ ಹೆಸರು ಬಂತು ಈಗಲೂ ಮಂತ್ರಾಲಯದಲ್ಲಿ ಮಂಚಾಲಮ್ಮ ತಾಯಿಯ ದೇವಾಲಯವಿದೆ ಮಂತ್ರಾಲಯ ಶ್ರೀ ಗುರು ರಾಘವೇಂದ್ರ ದೇವಾಲಯ ತುಂಗಾ ನದಿಯ ತಟದಲ್ಲಿದೆ ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ವಸಂತ ಪಂಚಮಿಯನ್ನು ಏಕೆ ಆಚರಿಸಲಾಗುತ್ತದೆ ಅಂತ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ ಸರಸ್ವತಿ ಜಯಂತಿಯ ಪ್ರಯುಕ್ತ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಪೂರ್ಣಿಮಾಗುರು ಪೂರ್ಣಿಮಾ ಗುರು ಅವರೇ ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿದಿನ ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವಾ ಮಂತ್ರಾಲಯ ದೇವಾಲಯ ಭಾರತದ ಯಾವ ರಾಜ್ಯದಲ್ಲಿದೆ ಎ ಉತ್ತರ ಪ್ರದೇಶ ಬಿ ಮಧ್ಯಪ್ರದೇಶ ಸಿ ಕರ್ನಾಟಕ ಡಿ ಆಂಧ್ರ ಪ್ರದೇಶ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸ್ರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರಾಲಯ ಶ್ರೀ ರಾಘವೇಂದ್ರ ಸ್ವಾಮಿಗಳ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ಮಂತ್ರಾಲಯ ಶ್ರೀ ರಾಘವೇಂದ್ರ ಸ್ವಾಮಿ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸೊಬ್ರಾಗಿದ್ರೆ ಚಾನೆಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ಓಂ ತವ ತವ ಸಕ್ವ ನಾಮೃತೇ ದಶ ಮೂರ್ತೆ ತವ ಸಂತತ ಭಕ್ತೆ ॐ तव पादार्चनसक्षते तव नामामृतमद्मते दशदिव्यामदृशमूर्ते तव सन्तत ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत ॐ तव पादार्चनसक्षते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्षते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्षते तव नामामृतमद्मते दशदिव्यामृशमूर्ते तव सन्तत ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत ॐ तव पादार्चनसक्षते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्षते तव नामामृतमद्मते दशदिव्यामृशमूर्ते तव सन्तत भक्वते ओ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ओ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृतमद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृतमद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्षते तव नामामृतमद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्षते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृतमद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्षते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृतमद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृतमध्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ओ तव पादार्चन सक्षते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत ॐ तव पादार्चन तव तव नामामृत मद्मते दृशमूर्ते तव सन्तत ॐ तव पादार्चनसक्ते तव नामामृतमद्मते दशदिव्यामदृशमूर्ते तव सन्तत ॐ तव पादार्चनसक्ते तव नामामृत मद्मते दशदिव्यां दृशमूर्ते तव सन्तत ॐ ओ तव पादार्चनसक्ते तव नामामृत मद्मते दश दिव्यामदृशमूर्ते तव सन्तत भगवते तव पादार्चनसक्ते सक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत ॐ तव पादार्चनसक्षते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्षते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्षते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्षते तव नामामृतमद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्षते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृतमद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्षते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्षते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ओ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृतमद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्षते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्षते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्षते तव नामामृतमद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्षते तव नामामृतमद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्षते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्षते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृतमद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्षते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्षते तव नामामृतमद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृतमद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृतमध्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ओ तव पादार्चन सक्सते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत ॐ तव पादार्चन सक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत ॐ तव पादार्चनसक्सते तव नामामृतमद्मते दशदिव्यामदृशमूर्ते तव सन्तत ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यां दृशमूर्ते तव सन्तत भगवते तव पादार्चन सक्षते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत ॐ तव पादार्चन सक्सते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत ॐ तव पादार्चनसक्षते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत ॐ तव पादार्चनसक्षते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृतमद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्षते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्षते तव नामामृतमद्मते दशदिव्यामदृशमूर्ते तव सन्तत ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत ॐ तव पादार्चनसक्षते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्षते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्षते तव नामामृत मद्मते दशदिव्यामदृशमूर्ते तव सन्तत ॐ तव पादार्चनसक्सते तव नामामृतमद्मते दशदिव्यामदृशमूर्ते तव सन्तत ॐ तव पादार्चनसक्षते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृत मद्मते दशदिव्यामृशमूर्ते तव सन्तत भगवते ॐ तव पादार्चनसक्सते तव नामामृतमद्मते दश दिव्यामदृशमूर्ते तव सन्तत